ॐ श्री गणेशाय नमः। ॐ श्री गुरवे नमः। ॐ श्री सरस्वत्यै नमः। ॐ नमो भगवते वासुदेवाय। ॐ श्री कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं द्वादशं दशकं वराहावतारवर्णनं भूम्युद्धरणवर्णनं च। स्वायम्भुवो मनुरथो जनसर्गशीलः दृष्ट्वा महीमसमये सलिले निमग्नां षष्ठारमापशरणं भवदङ्घ्रिसेवातुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजास्रजति मय्यवनिर्निमग्ना स्थानं सरोजभव स्थानं सरोजभव कल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयंभूः। अम्भोरुहाक्ष तव पादयुगौ व्यचिन्तीत् हा हा विभो जलमहन्यपिबं पुरस्तात् अद्यापि मज्जितमही किमहं करोमि इत्थं त्वदङ्घ्रियुगलं शरणैयत्तोऽस्य नासापुटात् समभवः नासापुटात् समभवः शिशुलोक इत्थं त्वदङ्घ्रियुगलं शरणैयतोऽस्य नासापुटात् समभवः शिशुकोलरूपी अङ्गुष्ठमात्रवपुरुत्पतितः पुरस्तात् भूयोऽथ कुम्भिसदृशः समजृम्भथास्त्वम् अब्रे तथाविधमुदीक्ष्य भवन्तमुच्चैः विस्मेरताौ विधिरगात् सह सूनुभिः स्वैः कोऽसावचिन्त्य महिमा किटिरुत्थितो मे नासापुटात् किमु भवेदजितस्य माया इत्थौ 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 विचिन्तयति धातरि शैलमात्रः सद्यो भवन् किल जगर्जितघोरघोरम् तन्ते निनादमुपकर्ण्य जनस्तपस्थाः सत्यस्थिताश्च मुनयो नुनुवुर्भवन्तम् तत्स्तोत्रहर्षुलमनः परिणद्य भूयः तोयाशयौ विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा प्रोत्क्षिप्तवालधिरवाङ्मुख घोरघोर्णः तूर्णप्रदीनजलदः परिघूर्णदक्ष्णा स्तोतॄन्मुनीन् शिशिरयन्नव तेरिथत्वम् अन्तर्जलन्तदनु सङ्कुलनक्रचक्रं भ्राम्यत्तिमिङ्गिलकुलं कलुषोर्मिमालम् आविश्य भीषणरवेण रसातलस्थान् आकम्पयन् वसुमतीमग वेशयस्त्वम् दृष्ट्वाथ दैत्यहतकेन रसातलन्ते सौवेशिताञ्झटिति कूटकिटीर्विभो त्वम् आपातु कानविगणय्य सुरारिखेटान् दंष्ट्राङ्कुरेण वसुधामदधास् सलीलम्
अभ्युद्धरन्नथ धरान् दशनाग्रलग्ना मुस्ताङ्कुराङ्कित इवाधिक पीवरात्मा उद्धूतघोरसलिलाज्जलधेरुदञ्चन् क्रीडावराह वपुरीश्वर पाहि रोगात्। नारायणाखिलगुरो भगवन्नमस्ते, नारायणाखिलगुरो भगवन्नमस्ते. Right, Bhagini. Some flow you made us some mistakes today. Second sloka, second and third pada. Can you repeat one more time? Yes, Bhagini. स्थानं सरोजकल्पय तत्प्रजानाम् one more time. Sorry. One more time. स्थानं सरोजभवकल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयंभूः. Okay, I think that you made us some mistakes last time in the flow. And third two parts say. 2 and 3, Bhagini? No. Third 3.2. Just 3.2. अद्यापि मज्जितमही अद्यापि मज्जति मही किमहं करोमि. Okay. And 9.1, Bhagini. दृष्ट्वाथ दैत्यहतकेन रसातलन्ते talante dirgha. Talante. Okay. Yeah, these are the things I noticed. Dhanyawad. Okay, you can start now, Bhagini. Ata dvatasham dashakam varahavatara varnanam bhumyuddharana varnanancha swayambhuvo manurato janasargashilaha drishtva mahimasamaye salile nimagnam srashtaramapasharanam bhavadangriseva तुष्टाशय मुनिजनैः सह सत्यलोके कष्टं प्रजा सृजति मय्यव निर्निमग्ना स्थानं सरोज भव कल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयंभूः अम्बोरुहाक्ष तव पाद युगं व्यचिन्तीत् हा विभो जलमहन्यपिबं पुरस्तात् अद्यापि मज्जति मही किमहं करोमि इत्तन्त्वदङ्घ्रियुगलं शरणय्यतोऽस्य नासापुटात् समभवः शिशुकोलरूपी अङ्गुष्टमात्रवपुरुत्पतितः पुरस्तात् भूयोत कुम्भिसदृशः समजृम्भस्तास्त्वम् अभ्रे तथाविधमुदीक्ष्य भवन्तमुच्चैः विस्मेरता विधिरगात् सहसूनभिस्वैः कोसावचिन्त्य महिमा किटिरुत्थितो मे नासापुटात् किमु भवेदजितस्य माया इत्थौ विचिन्तयति धातरि शैलमात्रः सद्यो भवन् किल जगर्जित घोरम् तन्ते निनादमुपकर्ण्य जनस्तपस्थाः सत्यस्थिताश्च मुनयो नुनुवुर्भवन्तम् तत्स्तोत्रहर्षुलमनाः परिणद्य भूयः तोयाशयं विपुलमूर्तिरवातरस्त्वम् ऊर्ध्व
प्रसारि परिधूम्र विधूतरोमा प्रोक्षिप्तवालधिरवां मुखघोरघोणः तूर्णप्रदीर्णजलतः परिगूर्णदक्ष्णा स्तोतॄन् मुनीन् शिशिरयन्नवतेरितत्वम् अन्तर्जलन् तदनु सङ्कुल नक्रचक्रम् भ्राम्यत्तिमिङ्गिलकुलं कलुषोर्मिमालम् आविश्य भीषणरवेण रसातलस्तान् आकम्पयन् वसुमती मगवेशयस्त्वम् दृष्ट्वा तदैत्यहतकेन रसातलान्ते संवेशितान् झटिति कूटकिटिर्विभो त्वम् आपातुकान् विगणय्य सुरारिखेटान् दंष्ट्राङ्कुरेण वसुधामदथाशलीलम् अभ्युद्धरन्नतधरा दशनाग्रलग्नमुस्ताङ्कुराङ्कित इवाधिकपीवरात्मा उद्धूतघोरसलिला जलधेरुदञ्जन् क्रीडावराह वपुरीश्वर पाहि रोगात् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते Very good, Bhagini. I didn't find any tension. धन्यवाद ಧನ್ಯವಾದ. ಧನ್ಯವಾದ. Next